धाता पुरस्ताद्यपदादहार शक्रः प्रवित्तान् प्रतिशस्ततस्रः तमेवं वित्तानमृतय भवति नान्यः पन्था अजनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वनारायणं हरिः विश्वमेवेदम्बुरुहस्तद्विस्तुपजीवति पदं विश्वस्यात्मेस्तशास्तकं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणम् नारायण परो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्मरत्नं नारायण परः नारायण परो ध्याताध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते पुवा तत् बहिस्तवत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविं समुद्रेन्तं विश्वशम्भुवम् कोशप्रतीकाशकं हृदयं चाप्यथो दुःखम् अथो दृष्ट्यामुदस्यान्ते नाभ्यापरितिष्ठति कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्तुलं पत्याकोशसन्दुभम् तस्यान्तेषु चिरं सूक्ष्मं तस्मात् सर्वं प्रतिष्ठितम् तस्य मध्ये महारक्तिर्भिस्तार्क्तिर्भिस्ततो दुःखः शोत्रभक्तिभजं तिष्ठन् आहारमजरः करिः वीर्यबोद्धमधस्यादीहस्तजस्तस्वसन्तता सन्तापयति स्वं देहमापाततलमस्तकः तस्य मध्ये मध्यशिखा अणीयोर्ध्वाल्यवस्थितः नीरतो यदमध्यस्थाद्वित्तुल्लेभेव भास्वरा दीपालशूपवत्तं भीताभा स्वस्य नूपमा तस्यास्तु खाजामध्ये परमात्मा व्यवस्थितः सब्रह्मशिवः सह विश्वेन्द्रः साक्षरपरमस्तराद् अर्थं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।